पूर्वोक्त एवं गुणविशेषणविशिष्टायामस्यां शुभतिथौ भगवद्भागवताचार्यकैङ्कर्यरूपेण प्रातः सन्ध्यावन्दन अर्घ्यप्रदानं करिष्ये। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। मुख्यकालातिक्रमणदोषपरिहारार्थं चतुर्थ अर्घ्यप्रदानं करिष्ये। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। असावादित्यो ब्रह्मा